अथ दशमं दशकम् वैकुण्ठवर्धितबलोऽथ भवत्प्रसादादम्भोजयोनिरसृजत् किल जीवदेहान् स्थास्नूनि भूरुह मयानि जातिं मनुष्यनिवहानपि देवभेदान् मिथ्याग्रहास्मि मतिरागविकोपभीतिरज्ञानवृत्तिमिति पञ्चविधांसृष्ट्वा उद्दामतामसपदार्थविधानदोनस्तेने त्वदीयचरणस्मरणं विशुद्ध्यै तावत्ससर्जमनसा सनकं सनन्दम् भूयः सनातनमुनिं च ते सृष्टिकर्मणि तु तेन नियुज्यमानास्त्वत्पादभक्तिरसिका जगृहुर्नवाणी तावत् प्रतिरुन्धतोऽस्य भ्रूमध्यतो जनिमृडो भवदेकदेशः नामानि मे कुरुपदानि च हा विरिञ्चेत्यादौ रुरोद किल तेन स रुद्रनामा एकादशाह्वयतया च विभिन्नरूपं रुद्रं विधाय दयिता वनिताश्च दत्त्वा तावन्त्यदत्त च पदानि भवत्प्रणुन्नः प्राह प्रजाविरचनाय च सादरं तम् रुद्राभिसृष्टभयदाकृतिरुद्रसङ्घसम्पूर्यमाणभुवनत्रयभीतचेताः माम प्रजासृज कमलभूर्भवदीरितात्मा तस्याथ सर्गरसिकस्य मरीचिरत्रिस्तत्रागिरः क्रतुमुनिः पुलः पुलस्त्यः अङ्गादजायत भृगुश्च वसिष्ठदक्षो श्रीनारदश्च भगवन्भवदङ्घ्रिदासः धर्मादिकानभिसृजन्नथ कर्दमञ्च वाणीं विधाय विधिरङ्गजसङ्कुलोऽभूत् त्वद्बोधितैस्तनकदक्षमुखैस्तनूजैरुद्बोधितश्च विररामतमो विमुञ्चन् वेदान् पुराणनिवहानपि सर्वविद्याः कुर्वन्निजाननगणाच्चतुरानोऽसौ पुत्रेषु तेषु विनिधाय ससर्गवृद्धिम् अप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत् जानन्नुपायमथ देहमजो विभज्य स्त्रीपुंसभावमभजन्मनुतद्वधूभ्या ताभ्यां च मानुषकुलानि विवर्धयं स्वम् गोविन्दमारुतपुरेश निरुन्धिरोगान् श्रीहरये नमः